विषयः अपूर्वमीमांसा प्रस्तोतारः प्राचार्याः एन् एस् रामानुजताताचार्याः बेङ्गळूरु अत्र प्रतिपाद्यविषयाः प्रथमतः अपूर्वविषये उपोद्घातः तत्र मीमांसकानां मतं तदनुसृत्य तन्त्रवात्तिकस्थ विचारसङ्ग्रहः अपूर्वविषयकः प्रस्तूयते तत्र पूर्वपक्षस्य विवरणं प्रथमं भवति तत्र च अनेक आक्षेपसमाधानादिकं प्रस्तूयते तदनुसृत्य मीमांसकानां सिद्धान्तः आक्षेपानां समाधानञ्च तदनन्तरं मीमांसकमतस्य वेदान्तिभिः अनभ्युपगमः वेदान्तसिद्धान्तस्य प्रस्तावश्च भवति वेदान्ते फलाधिकरणविषयकविचारः प्रवर्तते तदनन्तरं तत्त्वमुक्ताकलापे वेदान्तसिद्धविषयस्य प्रतिपादनं तदुपरि शङ्कासमाधाने च प्रस्तूयते अन्ते प्राभाकरमतेन अपूर्वविषये सिद्धान्तस्य उल्लेखः निगमने भवति अपूर्वमीमांसा इति शीर्षकम् अपूर्वमधिकृत्य विचारः मीमांसकैः अपूर्वनामकः पदार्थः अङ्गीक्रियते तद्विषये विचार्यते वेदबोधित इष्टसाधनताको धर्मः वेदबोधित अनिष्टसाधनताकः अधर्मः इति धर्माधर्मयोः लक्षणमुक्त्वा यागादिः धर्मः करञ्जभक्षणादिः अधर्मः तयोरेव इष्टानिष्टसाधनत्वयोः वेदेन बोधितत्वात् इति प्रतिपाद्य यागादिः धर्मः करञ्जभक्षणादि अधर्मः इति प्रतिपाद्य भङ्गुराणां नश्वराणां यागादिक्रियाणां कथं कालान्तरभावे स्वर्गादिरूप इष्टसाधनत्वम् इत्याशङ्क्य यागादिक्रियाभिः अपूर्वं जायते तत् फलपर्यन्तं तिष्ठति अतः अपूर्वद्वारा फलं जनयन्ति यागादयः इति प्रायः सर्वे दार्शनिकाः आतिष्ठन्ते तत्र अपूर्वसद्भावे किं प्रमाणम् अपूर्वञ्च किं रूपम् इत्यत्र विषये दार्शनिकेषु मतभेदो वर्तते तत्र आदौ मीमांसकमतम् उपन्यस्यामः चोदनापुनरारम्भः इति द्वितीयाध्यायप्रथमपादे पञ्चमं जैमिनीयं सूत्रम् इदम् अपूर्वसद्भावसाधकं सूत्रं तत्र भाष्यकारेण शबरस्वामिना एवं व्याख्यातं चोदनेति अपूर्वं ब्रूमः सूत्रे विद्यमानः चोदनः अपूर्ववाचकः चोदन अपूर्वम् अस्ति यतः आरम्भः शिष्यते स्वर्गकामो यजेते इति अत्र आरम्भो नाम फलस्य उत्पत्तिः स्वर्गकामो यजेते इति वाक्येन यागस्य फलं स्वर्गः अत्र उपदिश्यते अपूर्वं पुनरस्ति यतः आरम्भः शिष्यते स्वर्गकामो यजेते इति यतः कर्मणा स्वर्गादिफलारम्भः स्वर्गकामो यजेत इत्यादिना चोद्यते अतः अपूर्वमस्ति इति सूत्रार्थः भाष्यकारेण वर्णितः कर्मणा फलारम्भश्च अत्र कर्मणा फलोत्पत्तिर्भवति इति सूत्रेण उक्तं तावता अपूर्वं कथं सिद्ध्यते कर्मणा फलारम्भः चोद्यतां नाम तावता कथम् अपूर्वसद्भावः इति शङ्कायां भाष्यकारैः उक्तम् इतरथा हि विधानमनर्थकं स्यात् भङ्गित्वाद्यागस्य यदि अन्यत् अनुत्पाद्य यागः विनश्येत् अपूर्वम् अनुत्पाद्य यागः विनश्येत् फलम् असति निमित्ते न स्यात् यस्मात् उत्पादयति इति भाष्यं वर्तते तस्य अभिप्रायः एवं यागक्रिया नश्वरी इति प्रत्यक्षसिद्धम् अनुत्पाद्य यदि नश्येत् किञ्चित् अनुत्पाद्य यदि नश्येत् तदा कारणस्य यागस्य अभावात् कार्यं स्वर्गोऽपि न स्यात्
अतः अपूर्वम् उत्पाद्य यागः नश्यते अपूर्वं तु स्थिरं स्वर्गं जनयति अतः अपूर्वद्वारा यागस्य स्वर्गसाधनत्वं ततस्य यागस्य श्रूयमाणस्वर्गसाधनत्व अनिधानुपपत्तिरूपश्रुतार्थापत्तिप्रमाणेन अपूर्वं सिद्ध्यते इति भाष्यकारस्य आशयः स्वर्गसाधनत्वं श्रूयते नश्वरस्य यागस्य स्वर्गसाधनत्वं न सम्भवति स्वर्गसाधनत्वं नाम स्वर्गाव्यवहितपूर्ववर्तित्वं फलाव्यवहितपूर्ववर्तिन एव फलसाधनत्वं भवितुमर्हति अतः स्वर्गाव्यवहितपूर्ववर्तितरूपं यत् साधनत्वं यथेत स्वर्गकामः इति वाक्ये श्रुतं तत् साधनत्वं मध्ये अपूर्वोत्पत्तिं मना न निर्वहति सः श्रुतार्थापत्तिरूपप्रमाणेन अपूर्वं सिद्ध्यते इति भाष्यस्य अभिप्रायः तदुपरि स्वर्गादिफलवचनसामर्थ्यात् यागादिकं न विनश्यति इत्येव कथितं यागेन स्वर्गः भवति इत्युक्तं वा यागः न विनश्यति इत्येव कल्प्यतां किमर्थम् अपूर्वकल्पनया इत्याशङ्क्य यागादिकं न नश्यति इत्येतत् प्रत्यक्षविरुद्धम् अतः यागादिस्थूलरूपस्य नाशे अपि तत् सूक्ष्मरूपं न नश्यति तत् फलं जनयति वक्तव्यं तदपि सूक्ष्मरूपं किं रूपं क्रियात्मकं वा क्रियात्मकं चेत् तत् सूक्ष्मरूपं किमाश्रित्य तिष्ठति आत्मानं वा प्रदेयद्रव्यं वा नाद्यः विभौ निष्क्रिये आत्मनि तदसम्भवात् तेषां मध्ये जीवात्मनां विभुत्वम् अङ्गीक्रियते अतः क्रियारूपं यागस्य सूक्ष्मरूपं विभो आत्मनि न सम्भवितुमर्हति विभोः निष्क्रियत्वात् न द्वितीयः यागाश्रितं तत् सूक्ष्मरूपम् इति वक्तुं न शक्यते द्रव्याश्रितमिति वक्तुं न शक्यते यागे प्रदेयं यद्द्रव्यं तस्यापि नष्टत्वात् तस्य अनाशे कुतस्थं न दृश्यते यागः यदि न निश्यते अनन्तरमपि द्रष्टव्यं किल अस्माभिः सौक्ष्म्यादि इति चेत् एवं तर्हि बहुलतरम् अदृष्टं दृष्टविपरीतं कल्पनीयम् अविनष्टम् आस्ते तथापि न दृश्यते अदर्शने हेतुः सौक्ष्म्यं तस्यापि अदर्शने निमित्तम् इत्येवं तस्य तस्य अन्यत् कल्पनीयमिति अनवस्था भवति क्षणिकस्य कर्मणः स्थितिः सूक्ष्मरूपेण स्थितिः कल्पनीया भवति सूक्ष्मरूपेण स्थितापि कुतो नोपलभ्यते इत्यत्र कारणञ्च वक्तव्यं भवति इति महद्गौरवं स्यात् तस्मात् वरम् अपूर्वस्य कल्पनम् अतः सूक्ष्मरूपम् इति यागस्य सूक्ष्मरूपम् इति सूक्ष्मरूपं स्थिरतया वर्तते इति कल्पने कल्पनाधिक्यं भवति इति कृत्वा अपूर्वमिति किञ्चित् जायते इति भाष्यकारेण निरूपितं कुमारिलभट्टपादैः तन्त्रवार्तिके अतिविस्तरेण आक्षेपसमाधानपूर्वकम् अपूर्वसद्भावः समर्थितः तत्सर्वम् अत्र साररूपेण सङ्गृह्यते तत्र अयं पूर्वपक्षः वेदवाक्योपात्तस्वर्गयागादि सम्बन्धान्निधानुपपत्त्या चोदनैव अपूर्वं चोदितं भवति तस्मात् अस्त्यपूर्वम् इति यदुक्तं स्वर्गस्य यागस्य च साधिसाधनभावरूपः सम्बन्धः वेदवाक्येन प्रतिपादितः स च मध्ये अपूर्वं विना कथं न सम्भव कथं भवितुमर्हति इति अपूर्वं सिद्ध्यते इति यदुक्तं तन्न वस्तुसत्तावबोधनार्थानि प्रत्यक्षादीनि पञ्चप्रमाणानि अपूर्वमिति भवता यदुच्यते केन प्रमाणेन सिद्ध्यति इति पृच्छ्यते पञ्चप्रमाणानि वर्तन्ते न च अपूर्वे तानि प्रवर्तन्ते तत्र प्रत्यक्षेण तावत् न अपूर्वम् अवगम्यते रूपादिशून्यत्वेन चक्षुरार्थयोग्यत्वात् नापि अनुमानेन केनचित् लिङ्गेन सह साहचर्यस्य अदर्शनात् अनुमानं
साध्यहेतोः कुत्रचित् साहचर्ये दृष्टे सत्येव अनुमानं प्रवर्तते. इदानीं साध्यम् अपूर्वं तु अप्रत्यक्षं, तेन सह साहचर्यविशिष्टं लिङ्गमेव न दृश्यते अस्माभिः. तदेव न हि विशेषतः सामान्यतो वा अस्य अपूर्वस्य केनचित् सम्बन्धः अनुभूतपूर्वः. सर्वत्रैव च प्रत्यक्षाद्यदृष्टवस्तु सत्तावबोधाय अनुमानं न प्रभवति. प्रत्यक्षदृष्टवस्तुविषये एव अनुमानं प्रवर्तते. नापि शब्देन, शब्दो हि पदं वाक्यं वा, तत्र पदं न तावत् किञ्चित् साक्षादेतस्य वाचकमस्ति. एतेतस्य अपूर्ववाचकं पदं किमपि नास्ति. यत् अपूर्वमिति पदं तत् अन्वर्थत्वात् सुतराम् अस्तित्वं बाधते. प्रत्यक्षेण नागम्यते. तदा वाक्यस्य अवाचकत्वादेव अप्रामाण्यं. न च केचित् पदार्थाः श्रूयन्ते येषां भेदः संसर्गो वा अपूर्वं भवेत्. येऽपि शब्दान्तरादयः श्रुतिलिङ्गादयस्य शब्दप्रकाराः, तेऽपि च स्वभावसिद्धे वस्तुनि भेदे विनियोगे वा कारणं न सद्भावे कस्यचित्. अत्र श्रुतिलिङ्गादीनि सर्वाण्यपि भेदकानि प्रमाणानि वर्तन्ते. वस्तुनि स्वभावसिद्धे सति भेदः साधयितुं शक्यते. इदानीं वस्तु एव न दृश्यते किल इति. नापि अनुमानं तु न प्रवर्तते साहचर्यदर्शनाभावात्. नापि उपमानगम्यम् अदृष्टपूर्वस्य अदृष्टसदृशस्य च उपमान अवषयत्वात्. उपमानमपि दृष्टवशे एव किल प्रवर्तते. गोसदृशो गवयः इति. नापि अर्थापत्तिगम्यं स्वर्गादिफलयागादिसम्बन्धस्य अन्यथापि उपपन्नत्वात् अपूर्वं विनापि स्वर्गसाधनत्वं यागस्य उपपादयितुं शक्यते. अतः अर्थापत्तिर्न सम्भवति. कथमिति पश्चात् उपपादयिष्यति. वस्तुतः यागस्य स्वर्गसाधनत्वस्य श्रुतस्य अन्यथानुपपत्त्या अपूर्वं कल्प्यते इति श्रुतार्थापत्तिः अनुमाने प्रमाणमिति भवता कथ्यते. तदयुक्तं कल्प्यमानस्य अपूर्वस्य श्रुतसाधनत्वविरोधितया तदुपपादकत्व असम्भवात्. श्रुतं यत् साधनत्वं तस्य विरोधि इदम् अपूर्वम्. अतः इदं न भवति. कथं विरोधि इत्युक्ते उपपादयति. वस्त्वन्तरं हि कल्प्यमानं यागस्य साध्यं स्वर्गस्य यागस्य साध्यं स्वर्गस्य साधनं वा कल्प्येत. इदानीं भवता यत् अपूर्वमिति किञ्चित् कल्प्यते तत् यागसाध्यम् इति स्वर्गसाधनम् इति वा कल्पनीयं. तच्च उभयमपि श्रुतिविरुद्धं. स्वर्गयागयोरेव साध्यसाधनभावश्रवणात् यदेव स्वर्गकामः इति अनयोरेव साध्यसाधनभावः श्रूयते. मध्ये विद्यमानस्य साध्यसाधनभावः न श्रूयते. कथं नष्टः यागः विना अपूर्वं कालान्तर्भावि स्वर्गं साधयेत् अयं पृच्छति. कथं साधयेत् इति चेत् यदि शास्त्रादेवं गम्यते किं भवतो विरुध्यते. यागः स्वर्गं शास्त्रमस्ति. भवता कः प्रश्नः. ध्रियमाणेन वा फलं साधनीयमित्यत्र किं प्रमाणं. भवता यद् अपूर्वं कल्प्यते तेनापि फलं साधनीयमित्यत्र किं प्रमाणं वर्तते. किञ्च अपूर्वे कल्प्यतेपि कथं यागस्य फलसाधनत्वम्. अपूर्वमेव फलसाधनं भवेत्. तदा हि अपूर्वमेव फलसाधनं स्यात् न यागः. तदनन्तरं न यागस्य शक्तिरेव अपूर्वम् अथवा यागस्य अवान्तरव्यापारः अपूर्वम्. अतः व्यापारद्वारा साधनं भवितुमर्हति इति चेन्न शक्तिमति व्यापारवति च यागे नष्टे शक्तिव्यापारयोः निराश्रयोः अवस्था नासम्भवात्. लोके दण्डः चक्रभ्रमणद्वारा घटञ्जन इति तद्वारभूतः व्यापारः दृश्यते. अत्र तु शक्तिमान् यागोपि नष्टः व्यापारवान् यागोपि नष्ट एव. तथा च कथं
साध्यवादनभावः भवितुमर्हति. तदनन्तरम् अथवा कर्मविनाशेव फलं साधयिष्यति. शक्तिः मास्तु यागस्य नाशः भवति किल, सः नाशस्तु नाशस्य नाशो नास्ति. सः नाश एव स्वर्गरूपं फलं साधयिष्यति किमपूर्वेण. विनाशिनिः कर्मणि चोदिते शास्त्रप्रमाण्या प्रामाण्यात् विनष्टादेव कर्मणः फलं भविष्यति इति निश्चयात् कर्मनाशे एव वरं द्वारं भविष्यति. अत्र शास्त्रं किं वदति? यागः स्वर्गसाधनमिति वदति. यागस्तु विनाशी इति सर्वैः दृश्यते. विनाशिनः यागस्य यदा स्वर्गसाधनत्वं शास्त्रं बोधयति तर्हि विनाशे एव द्वारम् इति शास्त्रस्य अभिप्रायः. तथा च ध्वंसेन अन्यथा सिद्धत्वात् अर्थापत्तिः नावतरति इति वार्तिकारैः निरूपितम्. अपि च यागादेः फलं स्वर्गादि कालान्तरे एव भवति इति यदि नियमः तदा तदनुगुणतया स्थिरं निमित्तं कल्प्येत. कालान्तरे एव भवति इति को नियमः? तथा नियम एव असिद्धः. क्रियाफलसम्बन्ध प्रतिपत्तिमात्रचरितार्थासु चोदनासु अनुपात्ते कालान्तरे स्वभावात् आनन्तर्ये गम्यमाने कुत एतत् कालान्तरभाविफलं तत्सिद्ध्यर्थञ्च अपूर्वं कल्प्यते. अनेन शास्त्रेण यागस्य यागक्रियायाः स्वर्गस्य च सम्बन्धः प्रतिपादितः. याग अनन्तरमेव स्वर्गः भवति नाम कालान्तरे भवति इति कथं भवता कल्प्यते इति. न च यागाभिहितोत्तरं स्वर्ग अनुपलम्भात् फलं कालान्तरभावे इति कल्प्यम् इति वाच्यं. कर्त्रादिवैगुण्यात् फलानुपलम्भोपपत्ते नापि जन्मान्तरे फलोत्पत्त्यर्थम् अपूर्वकल्पना. सुखदुःखात्मकत्वेन समानेष्वेव जन्मसु क्रियानन्तरमेवेह स्तः स्वर्गनरकावपि. इदानीं जन्मसु सर्वेषु सुखं दुःखम् उभयमपि तत्र मिश्रितमेव उपलभ्यते. अतः अस्मिन्नेव जन्मनि यत् सुखं भवति तदेव यागजन्यं सुखमिति स्वीक्रियतम्. यद् अतिरिक्तं सुखं कुतः? न हि स्वर्गनरकौ नाम निरतिशयसुखदुःखस्वभावौ देशविशेषात्मकौ वा? यौ इहैव जन्मनि नानुभूयेयाताम्. अतः अयं किं वदति? इह जन्मनि अनुभूयमानं यत् सुखं तदेव यागफलं भवतु इति. अलौकिकानां विषये जिहासोपाधिस्योः अनुपपत्तेः कालान्तरे भवति इति अभिप्रायेण यः कोऽपि किमपि कार्यं न करोति लोके. यद् लौकिके प्रकृष्टे सुखदुःखे, अतः एवं वक्तव्यमिति मन्यते, यद् लौकिके प्रकृष्टे सुखदुःखे ते कर्मानन्तरमेव सम्भाव्येते इति स्वर्गनरकयोरपि ऐहिकत्वेन तयोः न पश्वाद्यपेक्षया विशेषः. पश्वादि दृष्टफलवत् ऐहिकसुखमेव स्वर्गः इति भवतु. अपि च अपूर्वस्य उत्पत्तिः अभिव्यक्तिर्वा न सम्भवति. इदानीम् अपूर्वं यागेन जायते इति उच्यते, अथवा पूर्वं पूर्वमेव स्थितं यागेन अभिव्यज्यते, आत्मनिस्थितम् अपूर्वम् अभिव्यज्यते इति वा वक्तव्यम्. अत्र उत्पत्तिर्वा अभिव्यक्तिर्वा न सम्भवति. कुतः? क्रमवर्तिभिः कर्मभिः न तावत् अपूर्वं युगपज्जन्यं. तत्र यागे एव अङ्गभूतानि कर्माणि अनेकानि वर्तन्ते, तानि सर्वाण्यपि क्रमेण जायन्ते. क्रमेण जायमानैः कर्मभिः अपूर्वं कथम् एककाले कथं जायेत? नापि क्रमशः जन्यम् एकैकर्मानन्तरम् एकैकम् अपूर्वम् इति चेत् तर्हि अनवयवत्वात् अतः नापूर्वम् उत्पद्यते नापि अभिव्यज्यते. कथम्? इन्द्रियार्थोपहेषान्नः संस्काराद्व्यक्तिरिष्यते न च यागादिभिः किञ्चित् संस्कृतं सम्प्रतीयते. सर्व अभिव्यक्तीनां संस्कारद्वारकत्वात् संस्कारान्तरम् अवश्यं कल्पनीयम्. अपूर्वस्थाने संस्कारः कल्पनीयो भवति, तत् पुनः स एव क्लेशः इति अप्रमाणता. एतच्च क्रियानन्तरम् अपूर्वम् उपलभ्येत
ततः अभिव्यज्यते इति ब्रूयाम यदि चास्य प्राग् अस्तित्वे प्रमाणं भवेत् पूर्वमेव अस्ति तत् यागेन अभिव्यज्यते इति कदा वक्तुं शक्यते प्रमाणे सति न तु तदुभयमपि अस्ति इति सर्वथा नास्त्यपूर्वम् इति पूर्वपक्षः कुमारवार्तिके तत्र सिद्धान्ते वर्ति योग्यतैव अपूर्वम् इति वर्ति योग्यतानां का इति विषये विवरणं क्रियते कर्मभ्यः प्राक् अयोग्यस्य कर्मणः पुरुषस्य वा योग्यता शास्त्रगम्याया परासा पूर्वमिष्यते कर्मणः कर्मभ्यः प्राक् अयोग्यस्य कर्मणः पुरुषस्य वा इदानीं यागकर्म अनुष्ठानात् पूर्वं पुरुषे फलयोग्यता नास्ति कर्मानन्तरं योग्यता भवति इति उच्यते किल भवद्भिः तादृशयोग्यतैव अपूर्वमिति उच्यते अस्माभिः एवञ्च फलयोग्यता कर्मयागानुष्ठाने अस्ति यागकर्तुः आत्मनः फलयोग्यता भवति तादृशयोग्यतैव अपूर्वम् इति वदति प्रधानकर्मणाम् अङ्गकर्मणां वा प्राक् करणात् स्वर्गादिप्राप्त्ययोग्याः पुरुषाः प्रधानकर्मणा अङ्गकर्मणाञ्च अनुष्ठानात् प्राक् स्वर्गादिफलयोग्याः न भवन्ति पुरुषाः कृतवश्च स्वर्गाख्यकार्य अयोग्याः ताम् उभयेमपि अयोग्यतां युधस्य प्रधानैः अङ्गैश्च कर्मभिः योग्यता उपजन्यते इति अवश्यं सर्वैरङ्गीकरणीयम् असत्यां तस्याम् अकृतसमत्वप्रसङ्गात् योग्यता नाङ्गीक्रियते चेत् फलमपि न भवति वृथाकरणं किमर्थं सैव च पुरुषगता वा क्रतुगता वा योग्यता शास्त्रेऽस्मिन् अपूर्वमिति व्यपदिश्यते एवञ्च यागादिभिः पुरुषे फलानुभवयोग्यता जायते कर्मणि वा फलानुभवयोग्यता जायते सा च फलपर्यन्तं स्थास्यति इति स्वीकुर्मः तदनन्तरं यत्तु प्रत्यक्षादिगम्यत्वम् अस्य नास्ति इति योग्यता प्रत्यक्षता न दृश्यते तत् सत्यं श्रुतार्थापत्तिव्यतिरिक्तैः न गम्यते अर्थापत्तिव्यतिरिक्तप्रमाणेन न गम्यते स तु अदोषः कुतः श्रुतार्थापत्तिरेवैका प्रमाणं तस्य चेष्यते शब्दैकदेशभावाच्च स्वर्गेषु आगम एव नः येन वाक्येन यागात् स्वर्गो भवति प्रयाजादिभिश्च प्रधानोपकारो भवति इति चोद्यते तेन अवश्यं विनष्टानाम् अविनिष्ठानामपि च एतेषां कापि स्वर्गकार्योत्पादनशक्तिरस्ति इति अभ्युपगन्तव्यं सर्वभावानाम् अशक्तानां कार्यारम्भकत्व असम्भवात् नियोगतश्च अत्र अतीतानामेव शक्तिः येष्टव्या कुतः क्षणिकत्वेन सर्वत्र नैकस्याभिः कर्मणः कथञ्चित् युगवद्वृत्तिः फले किमित भूयसां कर्माण्येव बहूनि सन्ति तानि क्षणिकानि भवन्ति अतः युगवद्वृत्तिः कर्मणा नैव भवति कर्मभिः योग्यता जायते योग्यता मिलिता सति फलं जनयति यदेभिः कर्म गृहीतं तदेभिः क्षणिकसूक्ष्मावयोगत्वात् फलं प्रति युगवत् भवितुमसमर्थं किमुत यान्यनेकात्मकानि दर्शपूर्णमासप्रभृतीनि यदा हि पूर्णमासो भवति न तदा दर्शः यदा दर्शः तदा पूर्णमासः तिरविनष्टः समुदाये यदा आग्नेयः तदा अग्निशोमीय उपांशयाजो नष्टः यदा तयोरेकः तदा इतरो न विद्येते इति योगपद्य असम्भवः तत् यदा दर्शपूर्णमासः तदवयव वा काञ्चित् पुरुषे शक्तिम् अनुत्पाद्येव विनश्येत् ततः प्रागवस्थातुल्यत्वात् उत्तरकर्मणां पूर्वकर्मभिः सह स्वरूपतः शक्तितो वा साहित्याभावात् न केवलकरणात् कश्चित् विशेषः इति सहितसाध्यत्वेन श्रूयमाणं फलं साहित्यासम्पत्त्या नोपपद्येत अतः तत्तत्कर्मभिः योग्यताः अनेकाः उत्पद्यन्ते ताः सर्वापि योग्यताः मिलित्वा फलयोग्यतां जनयन्ति तदेव अपूर्वमिति तेन साधितं तदेव यानि च अपि च
अवश्यञ्च कर्मानन्तरफलोत्पत्तिवादिनापि कर्मानन्तरं फलं भवति इति वादिनापि सर्वकर्मान्ते फलोत्पत्तिः वक्तव्या ततश्च यत्कर्मानन्तरीयं फलस्य तदेव एकं साधनं प्राप्नोति नेतराणि चिरविनष्टत्वात् अत्र लौकिककार्याण्यपि पाकः इत्युक्ते तत्रापि अनेकक्रियाः अवयवाः सन्ति तत्र चुल्लीनिक्षेपः ज्वालनं पात्रनिक्षेपः तण्डुलनिक्षेपः इत्यादयः अनेकाः क्रियाः वर्तन्ते तत्र सर्वाः अपि क्रियाः विक्लितं जनयन्ति इति वक्तव्यं तत्र का सर्वासु विक्रियासु काचन योग्यता अवश्यं स्वीकरणीया भवति अपि च यानि लौकिकानि कृषि घृतपान अध्ययनप्रभृतीनि कर्माणि कालान्तरफलत्वेन इष्यन्ते कृषिः अपि तेषामपि स्वरूपावस्थान असम्भवात् संस्कारैरेव तिष्ठद्भिः व्यवहारसिद्धिः ते तु संस्काराः अवैदिकत्वात् न अपूर्वशब्दाभिधेयत्वेन प्रसिद्धाः तस्मात् प्रागेव अनुष्ठानात् शास्त्रश्रवणवेलायामेव क्षणिक अनेक अङ्गप्रधानप्रयोगसाध्यं फलं ज्ञात्वा शास्त्रप्रामाण्यादेव बुध्यते नूनं केनापि आत्मना समस्तान्यङ्गप्रधानानि फलकालं यावत् तिष्ठन्ति प्रत्यक्षतस्य कर्मस्वरूपनाशदर्शनात् न शक्तिव्यतिरिक्तस्वरूपावस्थितिः शक्तिः योग्यता उभयोः पर्यायत्वम् अङ्गीकृतम् एवञ्च यागे नष्टेपि यागशक्तिर्वर्तते अनुवर्तते तदेव अपूर्वमिति अस्य अभिप्रायः यत्तु श्रुतः अन्यश्रुतकल्पनाप्रसङ्गः श्रुतस्य यागनिष्ठसाधनत्वस्य हानिः अश्रुतस्य अपूर्वनिष्ठसाधनत्वस्य कल्पनमिति तन्न अपूर्वस्य यागशक्तित्वात् अवान्तरव्यापारत्वाद्वा न हि शक्त्या अवान्तरव्यापारेण वा व्यवधानम् अकारणत्वम् आपादयति अवान्तरव्यापारे सत्यपि पूर्वतनस्य कारणत्वम् अस्त्येव काष्ठानामिव ज्वालया न च अवश्यं शक्तिमत्येव शक्त्या अवस्थातव्यं कार्यान्मेया हि सा यत्रैव कार्याय अलं तत्रैव कल्प्यते अतः यागशक्तिः आत्मन्येव कल्प्यते कुतः यागः नष्टो भवति किल अतः स्थिरे आत्मन्येव यागशक्तिः कल्प्यते आत्मन्येव तिष्ठति इति न विरोधः कार्यवशात् कल्प्यमाना शक्तिः यथा कार्यं निर्वहति तथा कल्पनीया इह च शक्तेः आत्मनिष्ठतैव कार्यं निर्वाह्यमिति कुतः फलसाधनयोः एकवर्तित्वं सामानादिकरणीयम् आवश्यकं निर्वाह्यमिति आत्मनिष्ठेव शक्तिः कल्प्यते इति न विरोधः इति तात्पर्यम् एतावदेव अवान्तरव्यापाराणां तत्त्वं यत् समीहितोपदेशेन प्रवृत्तेन साधनेन तत्सिद्ध्यर्थम् अन्तरा साध्यमानत्वं काष्ठैरिव ज्वालायाः तदुक्तं काष्ठैः पक्तव्यमित्युक्ते निर्दिष्टा ज्वलनक्रिया ज्वलनक्रियाविधत्वम् अन्तर्भवति अङ्कुरे जायमाने च वृक्षोऽपि उत्पन्नः इष्यते एतेन कर्मविनाशपक्षेपि दोषाः प्रसक्तव्याः यागविनाशे एव फलं जनयति इति उक्तं किल तत्रापि दोषः वक्तव्यः यस्यापि च कर्मविनाशादेव फलं भविष्यति इत्यभिप्रायः तस्यापि शुभ अशुभ एक अनेककार्यतत्प्रयोगविनाशानां प्राग्भावप्रध्वंसाभावानां वा अवस्तुत्वेन अविशेषात् फलभेदवैचित्य अनुपत्तिः नाशस्य अवस्तुत्वात् तत् फलसाधनं न भवति इति वक्तव्यम् अतः भावरूपमेव किञ्चित् उत्पद्यते इति वक्तव्यम् अपि च न कर्मविनाशेभ्यः स्वर्गादि श्रूयते फलं यागनाशे एव अपूर्वम् इति वर्तते किल अत्र श्रूय फलं तु श्रूयते यागस्यैव न तु कर्मविनाशस्य फलं श्रूयते विपर्ययाच्च नैतेभ्यः जातं यागस्य तद्भवेत् यागे यजेत स्वर्गकामः इति हि श्रूयते न यागाभावं प्रतिपद्येति यागनाशं प्राप्य स्वर्गं प्राप्नोति इति नोक्तं
तत्र भावांशसाध्यसाधनसम्बन्धनिष्ठे वाक्ये यस्तत्र अभावांशसाध्यसाधनसम्बन्धं कल्पयति अभावात् नाशः नाशस्य स्वर्गसाधनत्वं कल्पयति येन वेदस्तावतेन वेदस्तावत् अप्रामाणीकृतः स्यात् कुतः कर्मविनाशप्रभवं हि फलं न कथञ्चित् कर्मसम्बन्धि फलस्य कर्मणस्य सम्बन्धः वक्तव्यः किल कर्मविनाशेन साध्यमानं फलं कर्मसम्बन्धि कथं भवितुमर्हति यदैतत्सुखकामः इति वाक्ये कर्मसम्बन्धः फलस्य श्रुतः तद् अत्यन्तविपरीतत्वात् न हि अग्नियातपप्रभवो दाहः शैत्यसम्बन्धि इति उच्यते अथवा यागाते श्रुतं फलं तदभावादिति कल्प्यते तदैव स्वर्गे श्रुते तदभावफलम् इत्यपि कल्प्येत नापि अपूर्वपक्षेपि तुल्यमिदम् इति चेन्न तस्य कर्मफलशक्त्यात्मकत्वेन अत्यन्तभेदात् इदं तु अपूर्वं नाशरूपं न कर्मणस्य फलस्य च शक्तिः एवञ्च कर्मशक्तिः आत्मनि भवति तत्रैव फलानुकूला शक्तिश्च भवति सा शक्तिः तादृशशक्तिद्वयं फलसाधनमिति स्वीकुर्मः इति एवञ्च श्रुतार्थ अनुपपत्या यागादिक्रियाजन्यं तच्छक्त्यात्मकमपूर्वं कल्प्यते तत् फलपर्यन्तं स्थित्वा फलं जनयति इति मीमांसकानां सिद्धान्तः इदानीं वेदान्तविषये उच्यते वेदान्तिनां विषये यागादीनां क्षणविनष्टानां यागादीनां स्वर्गसाधनत्वं कथमिति वेदान्तरीत्या विचार्यते अमुं सिद्धान्तं बादरायणः नाङ्गीकरोति तथा हि ब्रह्मसूत्रेषु तृतीयाध्याये द्वितीयपाद अन्तिममधिकरणं फलाधिकरणं तत्र चत्वारि सूत्राणि फलमत उपपत्तेः श्रुतत्वाच्च धर्मञ्जयमिरतेव पूर्वं तु बादरायणो हेतुव्यपदेशात् इति इष्टानिष्टव्यामिष्टलक्षणं त्रिविधं कर्मफलं किं कर्मणः भवति इष्टं कस्यचित् कर्मणः इष्टं फलं भवति कस्यचित् कर्मणः अनिष्टं फलं भवति इष्टमिष्टम् अनिष्टं कस्यचित् कर्मणः भवति फलं भवति एतत् सर्वं किं कर्मणः भवति कर्माराधितात् ईश्वराद् इति सन्देहः ईश्वरादेव भवति उपपत्तेः स हि सर्वाध्यक्षः सृष्टिस्थितिसंहारान् विचित्रान् विदधत् देशकालविशेष अभिज्ञत्वात् कर्मिणां कर्मानुरूपं फलं सम्पादयति इति उपपद्यते फलम् अत उपपत्तेः इति कर्मणस्तु अनुक्षणविनाशिनः कालान्तरभाविफलं भवति इति अनुपपन्नम् अथोच्येत माभूत् कर्मानन्तरं फलोत्पादः कर्मकार्यात् अपूर्वात् फलम् उत्पत्स्यते इति तदपि नोपपद्यते अपूर्वस्य अचेतनस्य काष्ठलोष्टसमस्य चेतनेन अप्रवर्तितस्य प्रवृत्त्यनुपपत्तेः फलार्थम् अपूर्वं कथं प्रवर्तेत अचेतनत्वादेव अपूर्वसद्भावे प्रमाणाभावाच्च अर्थापत्तिः प्रमाणं मीमांसकैरुक्तम् अर्थापत्तिः प्रमाणमिति चेन्न ईश्वरसिद्धे अर्थापत्तिः क्षयात् ईश्वरः कश्चिदस्ति स एव फलं दास्यति अपूर्वं किमर्थमिति प्रथमसूत्रस्य अर्थः फलमतोपपत्तेः इति न केवलम् उपपत्तेरेव ईश्वरं फलहेतुं कल्पयामः किं तर्हि श्रुतत्वाच्च अत्र मीमांसका ईश्वरं नाङ्गीकुर्वन्ति अतः अपूर्वं फलसाधनतया उक्तोक्तः वेदान्तिनस्ति ईश्वरम् अङ्गीकुर्वन्ति इति ईश्वरेव फलं ददाति न केवलम् उपपत्तेरेव ईश्वरः फलं फलहेतुः किं तर्हि श्रुतत्वाच्च श्रूयते स वा एष महानज आत्मा अन्नादः बहुदानः अन्नादान अन्नं ददाति इति अन्नादः इति आङ्पूर्वकदाधातोः अन्नादः इति रूपं वस्तु वसुदानः वसुधनमपि स एव ददाति इत्यर्थः अन्नादः अन्नप्रदः वसुदानः वसुप्रदः इति द्वितीयसूत्रार्थः कर्मैव अपूर्वद्वारा फलं जनयति इति जैमिनिः स्वर्गकामो यजेत इति श्रुतेः उपपत्तेश्च
ಈಶ್ವರ ಫಲಂ ದದಾತಿ ಇತಿ ತು ಅನುಪಪನ್ನಂ ಅವಿಚಿತ್ರಸ್ಯ ಕಾರಣಸ್ಯ ವಿಚಿತ್ರಕಾರ್ಯಾನುಪಪತ್ತೇ ವೈಷಮ್ಯ ನೈಘ್ರಣ್ಯ ಪ್ರಸಂಗಾತ್ ತದ್ ಅನುಷ್ಠಾನ ವೈಯರ್ಥ್ಯ ಪ್ರಸಂಗಾಚ ಇತಿ ತೃತೀಯ ಸೂತ್ರಾರ್ಥ ಶ್ರುತತ್ವಾಚ ಇದೆ. ಈಶ್ವರೇವ ಫಲಂ ದದಾತಿ ಕರ್ಮಣ ಅಪೇಕ್ಷಾ ನಾಸ್ತಿ ಚೇತ್ ವೈಷಮ್ಯ ನೈಘ್ರಣ್ಯ ಸ್ಯಾತ್. ಅಥ ಕರ್ಮ ಪ್ರಸನ್ನ ಈಶ್ವರ ಫಲಂ ದದಾತಿ. ಬಾದರಾಯಣವಸ್ತು ಈಶ್ವರ ಫಲಂ ದದಾತಿ ಚೇತ್ ಪಕ್ಷಪಾತ ನಿರ್ದಯತ್ವಂಚ ಭವೇತ್. ಕರ್ಮಣಸ್ಯ ವಿನಷ್ಟತ್ವಾತ್ ಫಲಪ್ರಧಾನ ಶಕ್ತಿರ್ನಾಸ್ತಿ. ಅಥ ಕಿಂ ಫಲಪ್ರದಮಿತಿ ಶಂಕಾಯಾಂ ಬಾದರಾಯಣಃ ವದತಿ ಪೂರ್ವೋಕ್ತಂ ಈಶ್ವರಮೇವ ಫಲಹೇತುಂ ಮನ್ಯತೆ ಪೂರ್ವಂ ತು ಬಾದರಾಯಣೋ ಅಸ್ತಿ ಇತಿ ವರ್ತಯತ. ಧರ್ಮಾಧರ್ಮಯೋರ್ಭಿಃ ಕಾರ್ಯೈತೃತ್ವೇನ ಈಶ್ವರೋ ಹೇತುರ್ ವಿಪದಿಶ್ಯತೆ ಫಲಸ್ಯ ಚ ದಾತೃತ್ವೇನ. ಧರ್ಮಾಧರ್ಮಯೋ ಕಾರ್ಯೈತಾಪಿ ಸಹ ಫಲಸ್ಯಾಪಿ ದಾತಾ ಸಹ ಇತಿ ಶ್ರುತಿಃ ವದತಿ. ಏಷ ಏವ ಸಾಧುಕರ್ಮ ಕಾರಯತಿ ಲಭತೆ ಚ ತತಃ ಕಾಮಾನ್ ಮಯೇವ ವಿಹಿತಾನ್ ಇತಾನ್ ಇತಿ. ಕರ್ಮಾನುರೂಪ ಫಲದಾತೃತ್ವಾತ್ ನ ವೈಷಮ್ಯಾದಯೋ ದೋಷ ಇತಿ ಚತುರ್ಥಸೂತ್ರಾರ್ಥಃ. ಏವಂಚ ಕೇವಲಂ ಕರ್ಮ ವಾ ಅಪೂರ್ವಂ ವಾ ಚೇತನ ಅನಧಿಷ್ಠಿತಂ ಅಚೇತನಂ ಚೇತನ ಅನಧಿಷ್ಠಿತಂ ಕರ್ಮ ಅಪೂರ್ವಂಚ ಅಚೇತನಂಚ ಭವತಿ ತತ್ ಫಲಂ ಪ್ರಸೂತೆ ಇತ್ಯರ್ಥ ದೃಷ್ಟವಿರುದ್ಧಂ. ಯಥಾ ವಿನಷ್ಟಂ ಕರ್ಮ ನ ಫಲಂ ಪ್ರಸೂತೆ ದೃಷ್ಟವಿರೋಧಾತ್ ಏವಂ ಇಹಾಪಿ. ತಥಾ ದೇವಪೂಜಾತ್ಮಕ ಯಾಗಃ ದೇವತಾಂ ನ ಪ್ರಸಾದಯನ್ ಫಲಂ ಪ್ರಸೂತೆ ಇತ್ಯಪಿ ದೃಷ್ಟವಿರುದ್ಧಂ. ನಹಿ ರಾಜಪೂಜಾತ್ಮಕ ಆರಾಧನಂ ರಾಜಾನಂ ಅಪ್ರಸಾದ್ಯ ಫಲಾಯ ಕಲ್ಪತೆ ತಸ್ಮಾತ್ ದೃಷ್ಟಾನುಗುಣ್ಯಾಯ ಯಾಗಾದಿಭಿರಪಿ ದೇವತಾ ಪ್ರಸಕ್ತಿ ಉತ್ಪಾದ್ಯತೆ. ತಥಾ ಚ ದೇವತಾ ಪ್ರಸಾದಾದೇವ ಸ್ಥಾಯಿನಃ ಫಲೋತ್ಪತ್ತೇರುಪಪತ್ತೇಃ ಕೃತಮಪೂರ್ವೇಣ. ಏವಂ ಅಶುಭೇನಾಪಿ ಕರ್ಮಣಾ ದೇವತಾ ಕೋಪಃ ಶ್ರುತಿಸ್ಮೃತಿ ಸಿದ್ಧಃ ತತೇವ ಸ್ಥಾಯಿನಃ ಅನಿಷ್ಟಫಲಸಂಭವಃ. ತಸ್ಮಾತ್ ದೇವತಾ ಪ್ರೀತಿಕೋಪ ಅತಿರಿಕ್ತಂ ಅಪೂರ್ವಂ ನಾಸ್ತಿ ಉಪಪತ್ತೇಃ ಪ್ರಮಾಣಸ್ಯ ಚ ಅಭಾವಾದಿತಿ ವೇದಾಂತಿನಾಂ ಮತಂ. ಯತ್ವತ್ಪ್ರಿಯಂ ತದೇ ಪುಣ್ಯಂ ಇತಿ ತತ್ವಮುಕ್ತಕಲಾಪೇ ವೇದಾಂತದೇಶಿಕಾಸ್ಯ ಪ್ರಾಹುಃ ದ್ವಾರಂ ತತ್ತತ್ಫಲಾಪ್ತೇಃ ಶ್ರುತಿಭಿರವಧೃತೌ ದೇವತಾ ಪ್ರೀತಿಕೋಪೌ ವ್ಯಾಚಕ್ರೆ ದೇವಪೂಜಾಯಜನಮಿತಿ ನ ತನ್ನಶ್ರುತಂ ವಾಕ್ಯವಿದ್ಭಿಃ ದೇವಪೂಜಾಯಾಮಿತಿ ವರ್ತತೆ ಇಲ ಇದಂ ಭವದ್ಭಿಃ ನಶ್ರುತಂ ವಾ ಇತಿ ವರ್ತತೆ. ಆಮ್ನಾತೆ ಅಪೇಕ್ಷಿತೆ ಅರ್ಥೇ ನ ಚ ನಯ ನಿಪುಣೈಃ ಅಶ್ರುತಂ ಕಲ್ಪನೀಯಂ. ಅಪೇಕ್ಷಿತಃ ಅರ್ಥಃ ಇದು ವೇದೇನೈವ ಪ್ರತಿಪಾದ್ಯತೆ. ಅಶ್ರುತಂ ಕಿಮರ್ಥಂ ಕಲ್ಪನೀಯಂ ನೀತಿ ನಿಪುಣಃ ಭವಂತಃ ಇದಂ ಕಿಮರ್ಥಂ ಆಲೋಚಯಂತಿ ಇತಿ ಪರಿಹಸತೆ. ನೀತಿ ಅಶ್ರುತಂ ಕಲ್ಪನೀಯಂ ನೋಚೇತ್ ಸ್ಯಾತ್ ದತ್ತತೋಯಾಂಜಲಿರ್ಹ ಭವತಾಂ ರಾತ್ರಿಸತ್ರಾದಿ ನೀತಿ. ಅರ್ಥವಾದ ತತ್ರ ವಾಯುರ್ವೈಕ್ಷೇಪಿಷ್ಟ ದೇವತಾ ವಾಯುಮೇವ ಸ್ವೇನ ಭಾಗ್ಯ. ಅರ್ಥವಾದ ವಾಕ್ಯೇನ ದೇವತಾ ಪ್ರೀತಿ ಕಾರಣವಿದೆ ಲಭ್ಯತೆ. ಅರ್ಥವಾದ ವಾಕ್ಯನ ನ ಪ್ರಮಾಣ ಚೇತ್ ರಾತ್ರಿಸತ್ರಸ್ಯ ಅರ್ಥವಾದಿಕ ಪ್ರತಿಷ್ಠಾಬಲಂ ತೈರೇವ ಸ್ವೀಕೃತ. ತನ್ಯಾಯೇನ ಅತ್ರಾಪಿ ಅರ್ಥವಾದ ಉಕ್ತಂ ದೇವತಾ ಪ್ರೀತಿರೂಪಂ ದ್ವಾರಮೇವ ಸ್ವೀಕರಿತಾಂ ಅದೃಷ್ಟಂ ಕಿಮರ್ಥಂ ಇತಿ ಅಭಿಪ್ರಾಯ. ವ್ಯಾಖ್ಯಾತಂಚ ತೈರೇವ ಪದ್ಯಮಿದಮೇವಂ ಸ ಏವೈನಂ ಭೂತಿಂಗಮಯತಿ ಸ ಏನಂ ಪ್ರೀತಃಪ್ರೀಣಾತಿ ಏಷ ಏವ ಸಾಧುಕರ್ಮಕಾರ ಇತಿ ತಂ ಕ್ಷಿಪಾಂ ಯಜಸ್ರಂ ಅಶುಭ ಅಸುರಾನ್ ಇತ್ಯಾದಿಭಿಃ ಪ್ರಮಾಣಸಿತೈಃ ಈಶ್ವರಪ್ರೀತಿಕೋಪಾಭ್ಯಾಂ ಧರ್ಮಾಧರ್ಮಫಲಪ್ರಾಪ್ತಿ ಅವಗಮ್ಯತೆ. ಕಿಂಚ ಯಜದೇವಪೂಜಾಯಾಮಿತಿ ಯಜತೇಃ ದೇವಪೂಜಾವಾಚಿತ್ವಂ ವಿದ್ವದ್ಭಿಃ ಅವಗಮ್ಯತೆ. ಪೂಜನಂಚ ಪ್ರೀತಿಹೇತುಭೂತಃ ಸೇವಾವಿಶೇಷಃ ಇತಿ ಶ್ರುತಿಸಿದ್ಧಂ ಸುಪ್ರಸಿದ್ಧಂ. ಅತಃ ಯಜ್ಞಾದ್ಯಾರಾಧಿತಃ ಭಗವಾನ್ ಫಲಂ ದದಾತಿ ಇತಿ ವೈದಿಕಸಿದ್ಧಾಂತಃ. ನ ಚಾತ್ರ ಅಪೇಕ್ಷಿತೇ ಅರ್ಥೇ
ईश्वर संकल्पात्मने द्वारे श्रुतेव प्रतिपन्ने निरर्थकमेव अदृष्टरूपं किञ्चित् कल्पनीयं विध्यपेक्षितस्य अर्थवाद प्रतिबंधस्य अर्थस्य स्वीकार एव न्यायः इति मीमांसक मर्यादा अन्यथा रात्रिसत्रादि न्याय विरोधः रात्रिसत्र न्याये प्रतिष्ठन्ति हवा एते एता रात्रि रूपयन्ति इति अर्थवाद प्रतिबन्न प्रतिष्ठा फलतया अंगीक्रियते स्वर्गकामो यदेता इत्यादो स्वर्गस्वरूपे विधिवाक्य प्रतिपन्नेपि स्वरूप विशेष परिशोधनं यन्न दुःखेन संभिन्नम् इति अर्थवादवाक्येन क्रियते स्वर्गः नाम कः इत्युक्ते अर्थवादवाक्यमेव तत् प्रमाणीकृत्य भवद्भिः उच्यते क्रियते तच्च विध्यपेक्षितत्वात् अनुमन्यते विधिवाक्येनापि एवं तेषु तेषु अधिकरणेषु विध्यपेक्षित अर्थप्रतिपत्तिः अर्थवादादिभिरिति मीमांसकैरेव निर्णीतम् अतः श्रुतौ देवताप्रीतिकोपावेव द्वारभूतम् अदृष्टम् इति यत्तु भट्टपादैरुक्तं यागस्य स्वफलजनशक्तिरेव अपूर्वं यद्वा फलभूत स्वर्गादिनिष्ठा स्वोत्पत्तिशक्तिरेव तत् इति तदपि चिन्त्यं धर्मिणि यागे नष्टे तद्धर्मभूता शक्तिः कथं स्थास्यति धर्मणि फले अनुत्पन्ने च तत्शक्तिः पूर्वं कथम् उदेष्यते इति ननु शक्तिशक्तिमुतोः ऐक्यात् धर्मी अस्त्येव इति चेत् तर्हि धर्मकल्पनमेव व्यर्थं धर्मी अस्ति चेत् तदेव फलं धर्मधर्मिणो ऐक्यञ्च अन्यत्र निरस्तम् अत्र खादिनशङ्का ननु कर्मणां देवताराधनरूपत्वे कल्पान्ते पूर्वकल्पाराधिता देवता भ्रष्टाधिकाराः कल्पान्तरे पुनः अन्ये तत्प्रदस्थाः देवताविशेषाः पूर्वकल्प अनाराधितत्वात् पूर्वकल्पकृतकर्मफलजनकाः न भवन्ति अतः कथम् उत्तरकल्पे पूर्वकल्पकृतकर्मफलप्राप्तिः इति कादनशङ्का देवता अत्र समाधानं श्रुतिस्मृतिर्ममैवाज्ञा इति यस्य श्रुतिः स्मृतिश्च नियत आदेशरूपे प्रमाणसिद्धे स एकः सर्वकर्मसमाराध्यः पूर्वोत्तरकल्पवर्ति सकलदेवतान्तर्यामी न हि गलितपदो भवति नापि सुप्तवत् किमपि न जानाति देशिगरुडिवाक्यं येन पूर्वोत्तरकल्पवर्तिनोः अधिकारिणोः अधिपतिः अन्तर्यामी च भगवान् एव सर्वं फलं प्रदापयति यथा पूर्वोत्तराधिकारिणोः अधिपतिः महाराजः तत्तद्देशवर्तिनां तत्तत्फलप्रदानेन परिपोषकः इति लोकदृष्टमेतत् तर्हि स्वर्गाधिपतिः स एव भगवान् फलप्रदोस्तु हव्यकव्यभुगे एकस्तुं पितृदेवस्वरूपधृग इति हव्यकवयोः एकभोक्तृत्वात् मध्ये तन्निघ्नैः तैः किम् अन्तर्गुडुभिः स एव मध्ये एता देवता किमर्थं देवतामुखेन भगवत्समाराधनं हव्यभोक्तृत्वं तदेव पितृमुखेन कव्यभोक्तृत्वमिति शास्त्रप्रसिद्धिः अतः देवपितृप्रहाणवचनमसङ्गतं किञ्च कर्मभिराराधितो भगवान् सकलमपि फलं ददाति इति शास्त्रनिर्णयः ततश्च पूर्वस्मिन् कल्पे तैस्तैरधिकारिभिः कर्मविशेषसमाराधितः भगवान् उत्तरस्मिन् कल्पे तेषामेव कर्माराध्यत्वेन देवतात्वं पितृत्वञ्च ददाति तथा च तत्तद्देवतामुखेन भगवतेव आराधनीयत्वं तेषां विच भगवद्विशेषविशेषणभूतानां कर्माराध्यत्वमिति न विरोधः देवतानाम् आराध्यत्वे कथं भगवदाराधनत्वं तदाराधने वा कथं देवताराधनत्वम् इति यथा श्राद्धे निमन्त्रितब्राह्मणभोजने पितृदेवतयोः प्रीतिः सैव प्रीतिः फलदायिनी एवम् आराध्यदेवतान्तर्यामि भगवान् प्रीतः फलं प्रयच्छति इति वेदान्तिनां सिद्धान्तः प्राभाकरास्तु अपूर्वं स्वीकुर्वन्तः तस्य लिङ्गादिवाच्यत्वमपि स्वीकुर्वन्ति इति भाट्टमताद्विशेषः अस्मिन् मते अत एव एते वाच्यापूर्ववादिनः न तु अर्थापत्तिगम्य
तेषाम् अयमाशयः शिरध्वस्तं किल कर्म कालान्तरभावि फलसाधनं न भवति तस्मात् लिङ्गादेः वाच्योऽर्थः कालान्तरभावि फलसाधकं स्थायिकार्यमपूर्वं भवितुमर्हति इत्थं यदि न तदा स्वर्गकामो नियोज्यः कथं स्वर्गकामो यदेते इति वाक्ये अन्वयमर्हति अन्विताभिधानं हि वाक्यकृत्यं न खलु अनन्वितमर्थं कदाचिदपि वाक्यमभिधत्ते तच्च अपूर्वं सप्रधानम् अथवा प्रधानं न पुनः कौमारिकल्पनायामेव द्वारमात्रं तच्च भृत्यपोषणन्यायेन नियोज्ये पुरुषे स्वप्रसिद्धिः फलजनकमपि स्यात् राजा हि स्वकार्यनिर्वाहाय भृत्यान् पोषयति एवम् अपूर्वमपि स्वप्रसिद्धे नियोज्ये पुंसि फलं प्रयच्छति न च वाच्यं कामाधिकारे अपूर्वमस्तु नित्ये फलाभावात् अपूर्वं मा भूदिति एकत्र निर्णीतस्य शास्त्रार्थस्य अन्यत्रापि अविशेषात् कामाधिकारे लिङ्ग्वाच्यतया स्वप्राधान्येन अपूर्वे निर्णीते नित्ये फलाभावेपि तदेव अपूर्वं लिङ्ग्वाच्यं स्यात् इति एवञ्च अपूर्वम् इति स्वीकृत्य भाटमतातिरिक्तम् इदम् अपूर्वं शक्तिरूपम् इति तैः उक्तं तदपेक्षया अपूर्वम् इति कश्चन पदार्थः स्वीकृतः अस्मिन् मते अपि श्रुतदेवताप्रीत्यादिहानं अश्रुतकल्पनम् अपूर्वस्य प्राधान्यकल्पनम् इत्यादयः दोषाः सन्ति इति उपेक्षन्ते वेदान्तिनः अदृष्टम् अन्तःकरणपरिणामः इति साङ्ख्याः चेतसः वासना इति सौगताः पुंधर्मः इति न्यायवादिनः संस्कारपुंसेवेष्टां सुधय विभुरूपं किमपि तत्त्वान्तरमिति जैनैकदेशिनः पुद्गलरूपमिति तत्सयूथ्याः एते पक्षाः कल्पनामात्रत्वात् श्रुतिप्रमाणकैः उपेक्षणीयाः इति